अथ श्री अरुणाचलाष्टकम्। श्रीगुरुभ्यो नमः। हरिः ओम्। दर्शनादभ्रसदशी जननात् कमलालये काश्यां तु मरणान्मुक्ति स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलं तरणेन्दुजटामूलीं स्मरणादरुणाचलं समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलं काञ्चनप्रतिमाभासां वाञ्छितार्थफलप्रदं मां च रक्ष सुराध्यक्षं स्मरणादरुणाचलं बद्ध चन्द्रजटाजूटम् अर्धनारीकलेबरं वर्धमानदयाम्बोधिं स्मरणादरुणाचलं काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरीध्यान्यं स्मरणादरुणाचलं शिक्षयाखिलदेवारि भक्षितक्ष्वेलकन्धरं रक्षयाखिलभक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्तम् इष्टकामफलप्रदं शिष्टभक्तिसमायुक्तां स्मरणादरुणाचलं विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलं मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवीं स्मरणादरुणाचलं सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् दर्शनादभ्रसदशी जननात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलं तरुणेन्दुजटामौलिं स्मरणादरुणाचलं समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलं काञ्चनप्रतिमाभासां वाञ्छितार्थफलप्रदं मां च रक्ष सुराध्यक्षं स्मरणादरुणाचलं बद्धचन्द्रजटाजूटम् अर्धनारीकलेबरं वर्धमानदयाम्बोधिं स्मरणादरुणाचलं काञ्चनप्रतिमाभासां सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरीध्यानं स्मरणादरुणाचलं शिक्षयाखिलदेवारि भक्षितक्ष्वेलकन्दरं रक्षयाखिलभक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्त इष्टकामफलप्रदं शिष्टभक्तिसमायुक्तां स्मरणादरुणाचलं विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलं मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजै इन्द्रादिपूजितां देवीं स्मरणादरुणाचलं सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम् इति श्री अरुणाचलाष्टकं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।